హరి ఓం శ్రీమన్నారాయణేమో అరవై ఎనిమిదవ దశకము భగవంతుని సాక్షాత్కారము తవ విలో కృష్ణ గోపి తవ విలోకనా గోపి కా జనా ప్రమద సంకూల కృష్ణ పంకజేక్షణ ప్రమద సంకుల కృష్ణ పంకజేక్షణ అమృతధారయ కృష్ణ సంప్లృతాయివా అమృతధారయ కృష్ణ సంప్లుతాయివా స్తిమితతాం దధుः కృష్ణ త్వత్ పురోగతా స్తిమితతాం దధు కృష్ణ త్వత్ పురోగతా భగవంతుని సాక్షాత్కారాన్ని అనుభవిస్తూ చాలా చక్కగా మధురంగా రమ్యంగా కోలాటం చేసుకోవడానికి విధంగా ఈ విధంగా పాడడం జరుగుతుంది తవ విలోకనాథ్ కృష్ణ గోపికా జనా ప్రమద సంకుల కృష్ణ పంకజే అమృతధారయ కృష్ణ సంప్లుత ఇవ స్థిమిత కృష్ణ త్వత్పురోగత తదను కాచన కృష్ణ త్వత్కరాంబుజం तदनुकाचना कृष्ण त्वत्कराम्बुजं सपदि गृह्णति कृष्णानिर्विशङ्कितं सपदि गृह्णति कृष्णानिर्विशङ्कितं घनपयोधरे कृष्णासं निधाय सा घनपयोधरे कृष्णसं सा पुलकसंवृता कृष्णा चिरम् पुलकसंवृता कृष्णतस्तु चिरम् तदनु काचन कृष्णा त्वत्करम्बुजम् सपदि गृह्णति कृष्णा निर्विशङ्कितं घनपयोधरे कृष्ण सं निधाय सा पुलकसंवृता कृष्णतस्तु शीचिरम् तव विभो परा कृष्णं कोमलं भुजम् तव विभो परा कृष्ण कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत् निजगलान्तरे कृष्ण पर्यवेष्टयत् गलसमुद्गतं कृष्णप्राणमारुतम् गलसमुद्गतं कृष्णप्राणमारुतं प्रति निरुन्धति कृष्ण वातिहर्षुला प्रतिनुरुन्धति कृष्ण वातिहर्षुला तव विभो परा कृष्ण कोमलं भुजं निजगलान्तरे कृष्णा पर्यवेष्ट यत् गलसमुद्गतं प्रति निरुन्धति कृष्णा वाति हर्षूला अपगतत्र पा कृष्णा कापि कामिनी अपगतत्र पा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितम् तव मुखाम्बुजात् कृष्णा पूगचर्वितम् प्रतिगृहै यतत् कृष्णा वक्त्रपङ्कजे प्रतिगृह्य तत् कृष्णवक्त्रपङ्कजे निदधति गता कृष्ण पूर्णकामतां निदधति गता कृष्णपूर्णकामताम् अपगतस्तृपा कृष्णा कापि कामिनी तव मुकाम्बुजात् कृष्णा पूगचर्वितं प्रतिगृह्य तत् कृष्णवक्त्र पङ्कजे निदधति गता कृष्णा कामतां। विकरुणो वने कृष्णा संविहाय माम् विकरुणो वने कृष्ण संविहाय मा अपगतोऽसि का कृष्णा त्वामिह स्पृशेत् अपगतोऽसि का कृष्ण त्वामिह स्पृशेत् इति सरोषया कृष्णा तावदेकया इति सरोषया कृष्ण तावदेकया सजलोचनं कृष्णा वीक्षितो भवान् सजल कृष्ण वीक्षितो भवान् विकरुणो वने कृष्णा संलिखाय माम् अपगतो सिका कृष्णा त्वामीह स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदा कुलैः कृष्णवल्लभी इति मुदा कुलैः कृष्णवल्लभी सममुपागतो कृष्णायां मुनेतटे सममुपागतो कृष्णाया मुनेतटे मृदुकुचाम्बरैः कृष्णा कल्पितासने मृदुकुचाम्बरैः कृष्णकल्पितासने घुसृणभासुरे कृष्णपर्यशोभथाः घुसृणभासुरे कृष्णपर्यशोभदाः शोभथाः शोभदाः इति मुदाकुलैः कृष्णवल्लवीजनैः सममुपागतो कृष्णाया मुने तटे मृदुकुचाम्बरैः कृष्णा कल्पितासने घुसृणुभासुरे कृष्णा पर्यसोपधा कतिविधा कृपा कृष्णा केऽपि सर्वतो कतिविधा कृपा कृष्णा केऽपि सर्वतो धृतदयोदया कृष्णा केचिदाश्रिते धृतदयोदया कृष्णा केचिदाश्रिते कतिचिदिदृशा कृष्ण मादृशेष्वपेत् कतिचिदिदृशा कृष्ण मादृशेष्वपि अभिहितो कृष्णा भवान् वल्लभी जनैः अभिहितो कृष्णा भवान् वल्लभी जनैः कतिविधा कृपा कृष्णा केऽपि के सर्वतो द्रुतदयोदया कृष्णा केचिदाश्रिते कतिचि कृष्ण मादृशेष्वपीत्यभिहितो कृष्णा भवान् वल्लभी जनैः అయి కుమారి కృష్ణా నైవ శత అయి కుమరి కృష్ణ నైవ శం కఠినత కృష్ణ మయి ప్రేమ కాతరే కఠినత కృష్ణ మయి ప్రేమ కాతరే మయి తు చేసో కృష్ణవోనువృత్త మయి తు చేసో కృష్ణవోనువృత్తమిదం మయిత్ कृष्ण ऊचिवान् भवान् कृतमिदं मयित् कृष्ण ऊचिवान् भवान् अयि कुमारिका कृष्णा नैव शक्यतां कठिनता कृष्णा मयि प्रेम कातरे मयि तु चेतसो कृष्ण वोनुवृत्तये कृतमिदं मये कृष्ण ऊचिवान् भवान् यि नियतां राधे जीववल्लभाः अयि निषम्यतां राधे जीववल्लभा प्रियतमो जनो कृष्णा नेदृशो मम प्रियतमो जनो कृष्णानिदृशो मम तदिह रम्यतां कृष्ण रम्यमानिषी रम्ययामिनीः तदिह रम्यतां कृष्ण रम्ययामिनी तदि रम्यतां कृष्ण रम्ययामिनिश्वनुपरोधमित् कृष्ण आलपो विभो तदि रम्यतां कृष्ण रम्ययामिनिश्वनुपरो कृष्ण आलपो विभो अयिनि संयतां रथे जीववल्लभाः प्रियतमो जनो कृष्णानि दृशो मम तलिह रम्यतां कृष्णारम्ययामिनीश्वपरोधमिन्द कृष्णा आलपो विभो इति गिराधिकं कृष्ण मोद मे दुरैः इति गिराधिकं कृष्ण मोद मेधुरैः व्रजवधूजनैः कृष्ण सा कमारमन् व्रजवधूजनैः कृष्ण सा कारमन् कलितकौतुको कृष्णारासखेलने कलितकौतुको कृष्णरासकेलने गुरुपुरीपते कृष्ण पाहि मां गदात् गुरुपुरीपते कृष्ण पाहि मां गदात् इति गिराधिकं कृष्ण मोद व्रजवधूजनैः कृष्ण सा कलितकौतुको कृष्णरासखेलने గురుపురీ పదే కృష్ణ పాహి మాంగదాత్ ఈ చివరి వాక్యాన్ని మూడు సార్లు చెప్దాం గురుపురీ పదే కృష్ణ పాహి మాంగదాత్ గురుపురీ పదే కృష్ణ పాహి మాంగదాత్ గురుపురీ పదే కృష్ణ పాహి మాంగదాత్ భగవత్ సాక్షాత్కారము అను అరవది ఎనిమిదవ దశకము సమాప్తము ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ